श्रीगुरुभ्यो नमः। प्रधानवदेव तदुक्तम् इति इदम् अधिकरणम् एकस्यैव उपासनस्य प्रयोगभेदः इति अस्माभिः बहुवारम् उक्त एव विषयः। तं विषयं निर्धारयितुम् इदम् अधिकरणं प्रवर्तते। यथा अथ एषो अन्तरादित्ये हिरण्मयः पुरुषो दृश्यते इत्यत्र आदित्यान्तर्वर्तित्वेन एवमेव अक्षिणीपुरुषो दृश्यते इत्यत्र अक्षिवर्तित्वेनैव एक एव श्रुतः। तस्यापि तत्र औपाधिको भेदः वर्तते इति अङ्गीकृत्य प्रयोगद्वयं नाम चिन्तनं पृथगेव कर्तव्यम् इति तत्र उच्यते खलु। सः विषयः अत्र अस्मिन् अधिकरणे निर्धार्यते। वाजसनेयगे वदिष्याम्येव अहमिति वाग्दध्रे इत्यत्र अध्यात्मं वागादीनां प्राणः श्रेष्ठः अवधारितः अधिदैवतम् अग्न्यादीनां वायुः तथा छान्दोग्ये नाम बृहदारण्यके छान्दोग्ये च एकैकः सन्दर्भः दृश्यते। तत्र किं भवति प्राणोपासनस्य प्रकरणे वायुरपि उक्तः प्राणोपि उक्तः। वायोः कश्चन महिमा उक्तः, प्राणस्यापि कश्चन महिमा उक्तः। अनयोः वायुप्राणयोः वस्तुगत्या तत्त्वतः ऐक्यं वक्तव्यम् इति कृत्वा प्रयोग ऐक्यम् इति पूर्वपक्षः क्रियते। तथा नास्ति, पृथगेव प्रयोगः कर्तव्यः। नाम कर्म एकमेव, परन्तु चिन्तनं पृथगेव कर्तव्यम् इति अत्र सिद्धान्तः करिष्यते। अत्र पश्यतु, वदिष्याम्येव अहमिति वाग्दध्रे इति इत्युक्ते काचन आख्यायिका तत्र अस्ति। इन्द्रियाणां मुख्यप्राणस्य च कलहः तत्र वर्णनं किं वर्तते इत्युक्ते वदिष्याम्येव अहम् इति वाग्दध्रे वागिन्द्रियं धैर्यं प्रदर्शितवान्। किं धैर्यम् इत्युक्ते अहं वदिष्याम्येव, अविच्छेदेन वदिष्यामि इति सः गर्वं प्रदर्शितवान्। कियत्पर्यन्तं वक्तुं शक्यते, किञ्चित् कालमेव वक्तुं शक्यते। अनन्तरं किं श्रमरूपेण मृत्युना सः व्यापारं त्यक्तवान्, वागिन्द्रियं पराजयं प्राप्नोति इति तत्र वर्णनं वर्तते। इत्यत्र अध्यात्मं वागादीनां प्राणः श्रेष्ठः अवधारितः। अनया आख्यायिकया तत्र किं जातम्, अन्ते प्राणो नाम मुख्यप्राणः सः तत्र एतादृशीं प्रतिज्ञां कृतवान्, अहं सर्वदा व्यापारवान् भवामि इति। निद्राकालेपि तस्य व्यापारः वर्तते। एवञ्च सः स्वकीयात् व्यापारात् कदापि न उपरमते इत्येवं अध्यात्मं शरीरस्य अन्तः विद्यमानानां वागादीनां मध्ये कः श्रेष्ठः, प्राणः श्रेष्ठः इति अवधारितः। एवं वरिष्ठप्राण उवाच तत्रापि एवमेव, परन्तु तत्र उपासनद्वयं प्रयोगद्वयम् इत्यादिकं नास्ति। अत्र किं भवति, एवम् अध्यात्मं इन्द्रियाणां मध्ये मुख्यप्राणस्य उत्कर्षम् उक्त्वा अनन्तरम् अधिदैवतम् एकः अन्यः पर्यायः तत्र अग्न्यादीनां देवानां मध्ये वायुदेवतायाः उत्कर्षं प्रतिपाद्य एकम् उपासनं विहितं वर्तते इति एकः सन्दर्भः। तथा छान्दोग्ये वायुर्वावसंवर्गः इत्यत्र अधिदैवतम् अग्न्यादीनां वायुः संवर्गः अवधारितः। इयं संवर्गविद्या इति उच्यते। अपशूद्राधिकरणस्य सन्दर्भः अयं। छान्दोग्ये चतुर्थाध्याये तत्र रैक्वः इति स एव उपदिशति, राज्ञः कृते इदमेव उपासनम् उपदिशति। तत्रापि एवं पर्यायद्वयं वर्तते। वायुर्वावसंवर्गः संवृन्ते इति प्रलयकाले वायुः स्वस्मिन् अन्यानि भूतानि अवधारयति इत्येवं कथाम् उक्त्वा, कथा एव, यतोहि किं प्रलयकाले वायुरपि नास्ति, वायुरपि न स्यात्, तथापि अस्तु केनचित् रूपेण वायुरेव सर्वाणि भूतानि स्वस्मिन् प्रविलाप्य स्थापयति इत्येवं प्रलयकाले वायोः
माहात्म्यम् उक्त्वा अधिदैवतम् अग्न्यादीनां वायुः संवर्गः अवधारितः एवं प्राणो वाम संवर्गः इत्याध्यात्मं वागादीनां प्राणः। अत्रापि एवमेव शरीरस्य अन्तः अपि अन्येषां प्राणानां मध्ये नाम इन्द्रियाणां मध्ये प्राणस्य प्राधान्यम् अवधार्य विरतं वर्तते उपासनं विहितं वर्तते छान्दोग्ये बृहदारण्यके च। तत्र संशयः किं पृथगेव इमौ वायुप्राणौ उपगन्तव्यौ स्याताम् अपृथग् वा इति। अपृथगेव तावत् प्राप्तं तत्त्वाभेदादिति। तत्त्वतः प्राणस्य वायोश्च एकरूपत्वमेव, तत्त्वतः भेदो नास्ति इति कृत्वा बृहदारण्यकेपि तथैव अस्ति। इति तत्र आम् आम् तत्र द्वयमपि उक्तं वदिष्याम्येव अहमिति वाग्दध्रे इति अध्यात्मं वागादीनां प्राणः श्रेष्ठः अवधारितः। द्वयमपि अस्ति तत्र नोदाहृता तावदेव, तत्र सन्दर्भः दृश्यते चेत् स्पष्टं ज्ञायते। अत्र पृथगेव चिन्तनं वा उत अपृथग् वा इति संशयः। उपासनम् एकमित्यत्र सन्देहः एव नास्ति। उपासनम् एकं विद्यैक्यं स्वीकृतम्। उपासनम् एकमिति निर्णीतं, प्रयोगः पृथक् कर्तव्यो न वा, भेदेन प्रयोगः कर्तव्यः इति निर्धारयितुमेव अधिकरणं तदेव। तत्र तत्त्वतः भेदो नास्ति वायुप्राणयोः इति कृत्वा पृथक् चिन्तनं नावश्यकम् इति पूर्वपक्षः क्रियते। न हि अभिन्ने तत्त्वे पृथग् अनुचिन्तनं न्याय्यम् इति। दर्शयति च श्रुतिः अध्यात्मम् अधिदैवतं च तत्त्वाभेदं तत्त्वतः अभेदं च दर्शयति श्रुतिः। अग्निर्वाग् भूत्वा मुखं प्राविशत् इति। अग्निदेवता वाग् भूत्वा मुखं प्राविशत् इति अस्ति। इत्यारभ्य तथा त एते सर्वे एव समाः सर्वे अनन्ताः इति आध्यात्मिकानां प्राणानाम् आदिदैविकीं विभूतिम् आत्मभूतां दर्शयति। आध्यात्मिकानां प्राणानाम् आदिदैविकी विभूतिः इति एतेषां परस्परं भेदो नास्ति इति ऐक्यं दर्शयति। तथा अन्यत्रापि तत्र अध्यात्मम् अधिदैवतं च बहुधा तत्त्वाभेददर्शनं भवति। इदं च तत्र अधिकरणे निर्धारितमपि तत्त्वतः भेदो नास्ति। भेदश्च वर्तते, औपाधिकभेदश्च निर्णीतः तदपि अस्ति। न वायुक्रिये पृथगुपदेशात् इत्यधिकरणे पूर्वमेव। क्वचिच्च यः प्राणः सः वायुः इति विस्पष्टमेव वायुं प्राणं च एकं करोति। तथा उदाहृतेऽपि वाजसने ब्राह्मणे यतश्चोदेति सूर्यः इत्यस्मिन् उपसंहारश्लोके मन्त्रे, श्लोके नाम मन्त्रे, प्राणाद्वा एष उदेति प्राणे अस्तमेति इति प्राणेनैव उपसंहरन् एकत्वं दर्शयति। सूर्यादीनां देवतानां प्राणाद्वा एष उदेति प्राणे अस्तमेति इति प्राणेन एव च अध्यात्मम् अधिदैवतं च ऐक्यं तत्त्वतः अभेदं दर्शयति। तस्मात् एकमेव व्रतं चरेत् प्राण्यात् चैव अपान्याच्च इति च प्राणव्रतेन एकेनैव उपसंहरन् एतदेव दृढयति इति। व्रतम् इत्यनेन सर्वेषां क्रमेण अध्यात्मं विद्यमानः यः प्राणः सः अधिदैवतं वायुः। एवं रीत्या प्रत्येकं वर्तते। तस्माद् एकमेव व्रतं चरेत्। व्रतम् इत्यनेन एक एव व्यापारः, तत्र व्रतशब्देन व्यापारः तस्य व्यापारः उक्तः। एवम् एकमेव व्रतं चरेत् प्राण्याच्चैव अपान्याच्च। प्राणनम् अपाननम् एतत् सर्वं व्रतशब्देन अत्र उक्तम् इति च प्राणव्रतेन एकेन उपसंहरन् एतदेव दृढयति। तथा छान्दोग्येऽपि परस्तात् महात्मनश्चतुरो देवः एकः कः स जगार गृणाति इति उच्यते खलु, निगीरणं कृतवान्।
वदति इति अर्थो नास्ति। गीर्णवान् अन्तः स्वीकरोति गीर्णवान् इति अत्र व्याख्याने अर्थो लिखितः। एको देवः कः प्रजापतिः जगार गीर्णवान् उपसंहृतवान् इत्यर्थः। महात्मनः इति द्वितीया बहुवचनं। चतुरः चतुस्सङ्ख्याकान् अग्निसूर्य दिक्चन्द्रान् अपराश्च वाक् चक्षुश्रोत्रमनोरूपान् एको देवः प्रजापतिः जगार। तत्र तात्पर्यं न, अत्र ऐक्यम् उक्तमिति। प्रजापतिः जगार इत्यत्र तात्पर्यं न, अत्र अन्यांश्च अग्निसूर्यदिक्चन्द्र चन्द्रान् अपराश्च वाक् चक्षुश्रोत्रमनोरूपान् इति अस्ति। एतेन एतेषां तत्त्वतः अभेदो ज्ञायते इत्यत्रैव तात्पर्यम्। एवम् एकमेव संवर्गं गमयति, नाम संवर्गविद्यायां प्रत्येकं संवर्गो नास्ति, एक एव संवर्गः इत्यनेन तत्त्वतः अभेदः ज्ञायते। प्रत्येकं विलापनं प्रविलापनं नास्ति इति। एकमेव संवर्गं गमयति, न ब्रवीति एकः एतेषां चतुर्णां संवर्गः अपरः अपरेषामिति। एकेषां न, एकः एतेषां, तत्र इत्युक्ते न एकः इति नो, इत्युक्ते पार्थक्यं न दर्शयति, ऐक्यमेव दर्शयति, पार्थक्यं न दर्शयति। यदि दर्शयेत् तर्हि कथं वक्तव्यम्? एकः एतेषां चतुर्णां संवर्गः अपरः अपरेषाम् एवं वक्तव्यमासीत्, तथा श्रुतिर्न वदति। तस्मात् अपृथक्त्वम् उपासनस्य इति। एवं तत्र अध्यात्मं इंद्रियाणां प्राणे लयः पृथक् उक्तः, अनन्तरं अन्येषां वायौ लयः इति पृथक् नास्ति इति। यदि एवं पृथक् उक्तः स्यात् स्यात्, तथा नोक्तं। तत्र आख्यायिकायामपि एक एव संवर्गः उक्तः, तस्मात् अनयोः ऐक्यमेव वक्तव्यं, तत्त्वतः ऐक्यं वक्तव्यम् इति। तत्त्वतः देवतारूपेणैव वक्तव्यं वस्तुगत्या, पृथक् अन्या देवता नास्ति, देवतारूपेण ऐक्यं वक्तव्यम् इत्येव तात्पर्यम् इति। आम्, तदेव मया उक्तं। वायुः इति अभिमानी देवता उच्यते, अत्रापि अभिमानी देवता सा एव इति। अभिमानी देवतायाः ऐक्यम्। वायुः उच्यमानः भौतिकः, नाम आदिदैविकः नाम शरीरासम्बद्धः वायुः सोऽपि कश्चन भूतपदार्थः। सत्यं, भौतिकः वायुः, शरीरे सम्बद्धः प्राणः इति सोऽपि भौतिकः विलक्षणः विलक्षणा देवता चेतनः। तर्हि इदानीं देवतायाः एव तदेव उच्यते मया, देवता एव। इदानीं देवता विवक्षया एतत् नेतव्यमिति, देवता अभिमानी देवता अभिप्रायेण इदमुच्यते इति वक्तव्यं। सत्यम्, एवम् अत्र प्रश्नं कृत्वा ब्रह्मविद्याभरणे इति किमुक्तं, न वायुक्रिये पृथगुपदेशात् इत्यत्र नाम भेदः उक्तः। शरीरान्तःसञ्चारी वायुः प्राणः इति न, प्राणस्तु अन्य एव पदार्थः इत्युक्तं खलु। तत्त्वतः ऐक्यं खलु आयाति। तत्त्वतः ऐक्येपि इदं पदार्थद्वयं पृथगेव मन्तव्यम् इत्युक्तं किल। तर्हि एतत् कथं चिन्तयितुं शक्यते इत्युक्तं प्रश्नं कृत्वा किमुक्तं, देवता एका इति। तत्त्वतः एकत्वेपि अनयोः लोकव्यवहाररीत्या भेद एव वक्तव्यः। वायोः प्राणस्य च भेद एव वक्तव्यः इति अधिकरणे निर्धारितं। तर्हि कथम् इदं भवता वक्तुं शक्यते इति पृष्टं। तदानीं पूर्वपक्षिणा उक्तं, तत्त्वतः ऐक्यमादाय उपासनस्य एकत्वम् इति इत्यपि वयं न वदामः, किन्तु देवतायाः एकत्वम् आदाय। देवतायाः अत्र विवक्षा वर्तते। देवतायाः तत्त्वतः इत्यपि न, देवता एका एव। देवतापरत्वेन अत्र पूर्वपक्षः नेतव्यः इति।
देवता एव खलु उपास्या देवतायाः उपास्यत्वं वक्तव्यं सा एका इत्येव औपाधिकोऽपि भेदः नावश्यकः इत्युक्त्वा अत्र पूर्वपक्षः उपसंहर्तव्यः इति अत्र उक्तं वर्तते। सिद्धान्ते तैः उक्तं देवतापरत्वम् उच्यते चेदपि स्थानभेदेन औपाधिकभेदम् अङ्गीकृत्य अत्र भेदेन चिन्तनं कर्तव्यमिति सिद्धान्ते व्यवस्थापनीयमिति। एवं देवतायाः उपास्यत्वस्वीकारेपि अत्र पृथगेव चिन्तनं कर्तव्यं यतः औपाधिकस्तु देवतायाः अपि एवं तद् वक्तव्यमेव किमर्थं तावद्दूरं गन्तव्यम् अत एव तथा उच्यते चेदेव हिरण्यश्मश्रुः हिरण्यकेशः इत्यत्रापि परमात्मपरत्वे निर्णीते परमात्मा एक एव तथापि अक्षय आदित्यरूपस्थानभेदेन यदा आम्नानं वर्तते पृथग् आम्नानं वर्तते तदा पृथक् चिन्तनार्थमेव तथा आम्नानमिति मन्तव्यं तस्मात् तथैव कर्तव्यमिति सिद्धान्तश्च करिष्यते। एवं प्राप्ते ब्रूमः पृथगेव वायुप्राणौ उपगन्तव्यौ इति कस्मात् पृथक् उपदेशात् आध्यानार्थो हि अयम् अध्यात्म अधिदैवत विभागोपदेशः सः असत्य आध्यानपृथक्त्वे अनर्थक एव स्यात्। यदि आध्यानं नाम ध्यानं चिन्तनं पृथक् न क्रियेत तर्हि पृथक् उपदेशः व्यर्थः स्यात्। ननु उक्तं न पृथक् अनुचिन्तनं तत्त्वाभेदादिति तत्त्वतः एकत्वं किल तस्मात् पृथक् अनुचिन्तनं मास्तु इति चेत् नैष दोषः। तत्त्वाभेदे अपि अवस्थाभेदात् उपदेशभेद दर्शने भेदवशेन उपदेशभेदवशेन अनुचिन्तनभेदोपपत्ते उपदेशभेदः सार्थकः कर्तव्यः तदर्थम् अनुचिन्तनभेदोऽपि आवश्यकः। श्लोकोपन्यासस्य च तत्त्वाभेदाभिप्रायेण उपपद्यमानस्य पूर्वोदितध्येय तत्र किमुच्यते अनेके उपदेशाः ऐक्योपदेशाः भवता प्रदर्शिताः सम्यक् सर्वोऽपि अयम् ऐक्योपदेशः तत्त्वतः ऐक्यं गमयितुम् अथवा उपासना ऐक्यं गमयितुम् उपास्यम् एकमेव तत्त्वतः एकमित्यर्थः। तत्त्वतः एकमिति किमर्थं प्रदर्शनीयम् इत्युक्ते अन्यथा उपासनभेदः स्यात् अत्र उपासनभेदो मा भूत् इत्यर्थं ये ऐक्योपदेशाः भवता प्रदर्शिताः ते सर्वे उपपद्यन्ते इति। श्लोकोपन्यासस्य च तत्त्वाभेदाभिप्रायेणाप्युपपद्यमानस्य पूर्वोदितध्येयभेद अनिराकरणसामर्थ्याभावः निराकरणसामर्थ्याभावः अत्र लेखने कश्चन क्लेशः दोषो नास्ति परन्तु दृष्ट्वा अन्यथा भवति। पूर्वोदितध्येयभेदनिराकरणं तदैव अपेक्षते खलु पूर्वं ध्येयभेदः उक्तः ध्येयस्य औपाधिकभेदः ध्येयस्य औपाधिकभेदमादाय पृथक् चिन्तनं विधातव्यम्। तत्र यानि वचनानि भवता उद्धृतानि तानि औपाधिकभेदमपि वारयन्ति इति नास्ति। वचनानि किं कुर्वन्ति तत्त्वतः अभेदं गमयन्ति तावदेव औपाधिकभेदोऽपि नास्ति इति न गमयन्ति तानि वचनानि। ध्येयभेदोऽपि आवश्यकः ध्येयस्य तत्त्वतः एकत्वम् आदाय उपासना ऐक्यं ध्येयस्य औपाधिकं स्थानकृतं भेदम् आदाय पृथकोपदेशबलात् प्रयोगभेदः इति। स यथा आम् आम् स यथा एतेषां प्राणानां मध्यमप्राणः एवं एतासां देवतानां वायुः इति च उपमानोपमेयकरणाम् इति। पश्यन्तु उपमानोपमेयभावः यदा उच्यते तदा भेदः आवश्यकः। अत्र किं जातं यथा एतेषां प्राणानां मध्यमप्राणः एवं एतासां देवतानां वायुः इत्यस्ति तर्हि वायोः प्राणस्य च कश्चित् भेदोऽपि उक्तः
एवम् इति यथा तथा इति तेन भेदोऽपि ज्ञायते इति एतेन व्रतोपदेशो व्याख्यातः इति। व्रतोपदेशः पक्ष्यमाणेन हेतुना अत्र व्रतोपदेशो नाम किं भवति तस्मादेकमेव व्रतं चरेत् प्राण्याच्चैव अपान्याच्च इत्यत्र यः व्रतोपदेशः कृतः क्रियोपदेशः अत्र व्रतोपदेशेन किं जातं व्याख्याने वर्तते यदि वायुप्राणयोः पृथक् ध्यानं स्यात् तर्हि ध्यानाङ्गव्रतभेदोऽपि स्यात् इह तु प्राणापाननिरोधात्मकव्रतैक्यश्रुतेः ध्यानैक्यमित्याह इति पूर्वपक्षे व्रतैक्योपदेशः इत्युक्तं किल तस्य रत्नप्रभायां व्याख्यानं यदि वायुप्राणयोः पृथक् ध्यानं स्यात् पृथक् ध्यानं मास्तु इति किल पूर्वपक्षः यदि पृथक् ध्यानं स्यात् तर्हि ध्यानाङ्गव्रतभेदोऽपि स्यात् ध्यानस्य अङ्गभूतं किञ्चित् व्रतं तस्यापि भेदः स्यात् किं तद् व्रतम् इत्युक्ते इह तु प्राण अपान निरोधात्मकव्रत ऐक्यश्रुतेः प्राणापानयोर्निरोधः तत्र प्राण अपानयोः निरोधः युगपदेव कर्तव्यः इति एकम् अङ्गम् उपासनायाः अङ्गम् इदं पृथक् न कर्तव्यम् इदं व्रतं तथा वक्तव्यं प्राणापानयोर्निरोधरूपं व्रतम् इदं व्रतं पृथक् न कर्तव्यम् इति अङ्गभूतस्य प्राणापाननिरोधस्य एकत्वं दर्शयति अनेन इत्येव स्यात् तस्य उपरि इदानीं खण्डनं कर्तव्यम् एतेन व्रतोपदेशोऽपि व्याख्यातः एकमेव व्रतम् इति च एवकारः वागादिव्रतनिवर्तनेन प्राणव्रतप्रतिपत्त्यर्थः इति पश्यन्तु अत्र एकमेव व्रतम् इत्यनेन किं विवक्षितं नाम वागादिसम्बन्धिव्रतं पृथक् न कर्तव्यम् इत्यर्थः इति एकमेव व्रतं नाम वागादिसम्बन्धिव्रतं पृथक् न कर्तव्यं किं स्यात् वागादिसम्बन्धिव्रतं नाम इन्द्रियनिरोधरूपं व्रतम् इन्द्रियनिरोधरूपस्य व्रतस्य पृथक् अननुष्ठानं सूचयितुम् अत्र एवकारः प्रयुक्तः इति वागादिव्रतनिवर्तनेन प्राणव्रतप्रतिपत्त्यर्थः प्राणव्रतम् अवश्यं कर्तव्यं प्राणनिरोधरूपं व्रतम् अवश्यं कर्तव्यम् इति प्रतिपादनार्थं सः उपदेशः कृतः अस्ति भग्नव्रतानि हि वागादीनि उक्तानि वागादीनां पृथक् व्रतं नास्ति तत् किमपि अङ्गभूतं किमपि कर्तव्यत्वेन प्रतीयते तद् पृथक् न कर्तव्यम् इति ज्ञायते एवञ्च किं जातम् इत्युक्ते प्राणव्रतप्रतिपादनेन वायुव्रतं पृथक् नास्ति इति न वायुव्रतं पृथक् अस्ति प्राणव्रतं वायुव्रतं च पृथगेव कर्तव्यम् तत् किम् इति प्राणोपासना तत्र निरोधः इति किमपि उक्तं व्याख्याने अस्माभिः तद् स्पष्टं न ज्ञायते किमपि अङ्गभूतमिति चिन्तयतु प्राणसम्बन्धि कश्चित् व्यापारः व्रतत्वेन उपासनाङ्गत्वेन उक्तः एवमेव वायुसम्बन्धि किमपि व्यापारः उपासनाङ्गत्वेन उक्तः एतद् व्यापारद्वयं पृथगेव कर्तव्यम् इति ज्ञायते तत्र तर्हि अत्र कृतः उपदेशः कथं सार्थको भवति इत्युक्ते इन्द्रियादिसम्बन्धी व्रतं पृथक् न कर्तव्यम् इत्येतदर्थं तथा उक्तम् इत्येव विवक्षा तद् निरोधो वा किमपि स्यात् आम् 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 तदेव वायुसम्बन्धि अस्मिन् एकस्मिन् उपासने वायुसम्बन्धिचिन्तनमेकं भवति किल तदङ्गत्वेन वायुव्रतम् इति किञ्चित् कर्तव्यम् एवं प्राणचिन्तनमिति किञ्चित् भवति तदङ्गत्वेन प्राणव्रतमपि पृथगेव कर्तव्यम् इन्द्रियादिसम्बन्धिव्रतं कर्तव्यं वा न कर्तव्यं व्रतं नाम तत्सम्बन्धि कश्चित् व्यापारः निरोधः इति किमपि चिन्तयतु तस्य अनुष्ठानप्रकारं न विद्मः एवं इन्द्रियादिव्रतव्यावृत्यर्थः न तु वायुव्रतव्यावृत्यर्थः स्पष्टं तावदेव तत् कथं ज्ञायते इत्युक्ते भग्नव्रतानि हि वागादीनि उक्तानि तानि मृत्युः श्रमो भूत्वा उपयेमे इति श्रुतेः
अत्र वागादीनि भग्नव्रतानि वर्तन्ते अत्र किमपि नास्ति अत्र व्रतं व्रतं नाम अवगतं व्रतं नाम विशिष्य निरोधः अस्माभिः बुद्धिपूर्वकनिरोधः इति न तेषां व्यापारनिवृत्तिरेव इन्द्रियाणि एतावत्पर्यन्तं व्यापारं कृतवन्ति सन्ति इदानीं निर्व्यापाराणि जातानि एकैकमपि इन्द्रियं स्वकीये व्यापारे प्रवृत्तं सत् सुषुप्तिकाले ततः व्यापारात् उपरराम एकैकमपि इन्द्रियं प्राणस्तु न उपरराम इति इदमेव अत्र व्रतनिवृत्तिः व्रतं व्रतम् इत्यनेन इदमेव उक्तं भग्नव्रतानि हि वागादीनि युक्तानि तानि मृत्युः श्रमो भूत्वा उपयेमे इति मृत्युः श्रमरूपं प्राप्य वागादि इन्द्रियं गृह्णाति मृत्युः श्रमरूपेण श्रमं जनयित्वा अथवा श्रमरूपेण आलङ्कारिकभाषया उच्यते मृत्युदेवः श्रमं जनयित्वा श्रमरूपं प्राप्य सुषुप्तिकाले वागादीनि इन्द्रियाणि ग्रसति प्राणं तु न कोऽपि ग्रसति अतः प्राणसञ्चारस्तु सुषुप्तिकाले अनुवर्तते गृह्णाति तदेव भग्नव्रतानि हि वागादीनि युक्तानि तानि मृत्युश्रमो भूत्वा उपयेमे इति श्रुतेः न वायुव्रतनिवृत्त्यर्थः वायुव्रतं न निवर्त्यते कुतः अथातो व्रतमीमांसा इति प्रस्तुत्य तुल्यवद् वायुप्राणयोरभग्नव्रतत्वस्य निर्धारितत्वात् तत्र प्रलयकाले वायोः निवृत्तिर्नास्ति वायुव्यापारो वर्तते इत्युक्त्वा तत्र उपसंहारः वर्तते इदं तु वस्तुतत्त्वं नोच्यते एवमेव उच्यते तावदेव उपासनां बोधयितुं तावदेव तथा उच्यते चेत् सुषुप्तिकाले सर्वस्य विलयः इत्यपि पक्षो वर्तते नित्यप्रलयः सुषुप्तिः सर्वस्य प्रलयः प्राणसञ्चारोऽपि नास्ति इत्यपि पक्षो वर्तते प्राणसञ्चारोऽपि नास्ति यत् प्रतीयते तत् तटस्थानामेव प्रतीयते सुप्तस्य तु नास्ति एव इति अस्ति परिभाषायामपि अस्ति पक्षद्वयमपि एकमेव व्रतं चरेति च उक्त्वा तेनो एतस्यै देवतायै सायुज्यं सलोकतां जयति इति वायुप्राप्तिं फलं ब्रुवन् वायुव्रतम् अनिवर्तितं दर्शयति वायुप्राप्तिं फलं ब्रुवन् तत्र देवतेत्यत्र वायुः स्यात् अपरिच्छिन्नात्मकस्य प्रेक्षितत्वात् पुरस्तात् प्रयोगाच्च सैषा अनस्तमिता देवता यद्वायुः इति किं भवति अत्र फलमुच्यते फलं देवताप्राप्तिः इत्येव वक्तव्यम् उभयत्रापि यतः अध्यात्मं यः प्राणः तस्य प्राप्यत्वं नास्ति तदु इदानीमेव सिद्धः प्राप्यत्वं कस्य वक्तव्यं देवतायाः वक्तव्यं देवतासायुज्यमेव अत्र फलं वक्तव्यम् एकमेव व्रतं चरेत् इति च उक्त्वा तेनो एतस्यै देवतायै सायुज्यं सलोकतां जयति इति वायुप्राप्तिं फलं ब्रुवन् वायुव्रतम् अनिवर्तितं दर्शयति अनिवर्तितमिति वा निवर्तितमिति वा अनिवर्तितं दर्शयति कथं दर्शयति एकमेवेति वदनदर्शनादीनि वाक्चक्षुरादीनां व्रतानि श्रम पश्यामि एकं क्षणं भवदुक्तम् अवगतम् अत्र व्याख्याने किमस्ति इति वदनदर्शनादीनि वाक्चक्षुरादीनां व्रतानि श्रमरूपमृत्युना भग्नानि इत्युक्त्वा प्राणस्य अभग्नव्रतत्वं निर्धारितं तत्र उपपत्ति प्राणस्य व्रतं न भग्नम् अभग्नव्रतत्वं निर्धारितं तथा ज्वलन तापादीनि अग्नि आदित्यानां व्रतानि भग्नानि इत्युक्त्वा ज्वलनं तापः इत्यादि तेषां व्यापाराः अग्न्यादीनां व्यापारान् व्रतत्वेन उक्त्वा तानि व्रतानि भग्नानि इत्युक्त्वा वायोरभग्नव्रतत्वं निर्धारितं
स यथा एतेषां प्राणानां मध्यमप्राणः स्थिरव्रतः एवं एतासां देवतानां वायुर्निग्लौ निग्लौ न निम्लोचन्ति वायुर्निम्लोचन्ति अन्या देवता न वायुः सैषा अनस्तमिता देवता यद्वायुः इति श्रुतेः अतः भग्नव्रतनिरासार्थम् एवकारः न वायुव्रतनिरासार्थम् इत्यर्थः तावदेव भग्नव्रतत्वम् अतः भग्नव्रतनिरासार्थम् एवकारः प्राणस्य व्रतं न भग्नं वायोर्व्रतं न भग्नम् अन्येषाम् इन्द्रियादीनां व्रतं भग्नम् इत्येव उच्यते यदि प्राणस्य अभग्नव्रतत्वकथनं वायोः भग्नव्रतत्वं वक्तुं यदि स्यात् तर्हि वायुदेवता प्राप्तिं फलत्वेन न श्रावयेत् एवमेव खलु भवता किमुक्तं अस्तु एतः तस्य व्रतमेव नास्ति वायोः व्रतमेव भग्नं चेत् तत् प्राप्तिः फलं नोक्तं स्यात् परन्तु वायुदेवतायाः प्राप्तिरेव फलत्वेन वक्तव्या प्राप्तिरेव फलत्वेन भवति तथा न अत एव उच्यते कुत्र इयम् उपपत्तिः इत्युक्ते अत्र एवकारः कस्य व्यावृत्त्यर्थः इत्येव निर्धारणीयं साक्षात् पूर्वपक्षस्य खण्डनार्थम् इदं नोच्यते एवकारेण कस्य व्रतं निराक्रियते अत्र एवकारो वर्तते प्राणस्य व्रतकथनेन वायोर्व्रतं निराक्रियते इति इदानीं मध्ये उक्तं तथा न प्राणस्य व्रतकथनेन वायोर्व्रतं न निराक्रियते किन्तु इन्द्रियाणां व्रतमेव व्रतं नाम व्यापारः स एव निराक्रियते न तु वायोर्व्रतं कुतः यदि वायोर्व्रतमपि निराकृतं स्यात् तर्हि वायुप्राप्तिः फलं न स्यात् तावदेव साक्षात् पूर्वपक्षस्य खण्डनार्थं न तथा योजयितुं न शक्यते इदं तु अवश्यं वक्तव्यं तदपि यदि इत्युक्ते एवं पश्यतु यदि वायुव्रतं नास्ति तर्हि इदं फलमेव न स्यात् कुतः प्राणप्राप्तिरेव अत्र वक्तव्या स्यात् प्राणप्राप्तिस्तु फलं न तन्न काम्यं भवति प्राण सिद्धमेव तस्मात् अयं गत्वा प्राप्नोति इत्युक्ते किं तत् देवतारूपं स्यात् अतः अत्र वायुदेवतायाः प्राप्तिरेव फलत्वेन वक्तव्या तस्मात् तदीयं व्रतं न निराकर्तव्यम् इत्येव आशयः एकमेव व्रतं चरेत् उक्त्वा एवं तज्जातं देवतेत्यत्र वायुः स्यात् अपरिच्छिन्नात्मकत्वस्य प्रेप्सितत्वात् तदेव पश्यतु देवतेत्यत्र वायुः स्यात् देवता हि इत्यत्र नास्ति भवतु देवतेत्यत्र देवता हि इत्यत्र इत्यस्ति वा देवता इत्यत्र अस्तु अत्र इति शब्दः अस्ति तत् स्थाने वायुः स्यात् अत्र वायोः ग्रहणं कर्तव्यं देवताशब्देन प्राणः गृह्यताम् इति पुनः पृच्छेत् तथा न अत्र देवताशब्देन वायुरेव ग्राह्यः कुतः अपरिच्छिन्नात्मकत्वस्य इति न अपरिच्छिन्नात्मकस्य प्रेप्सितत्वा अपरिच्छिन्नात्मकस्य तस्य तदपेक्षया तस्य प्राप्तुमिष्टत्वा तस्य कीदृशस्य यः अस्माभिः प्राप्तव्यः सः अपरिच्छिन्नात्मको भवेत् अस्तु तत्र आर्थिकम् अर्थं स्वीकृत्य व्याख्यातव्यं स्यात् स्वस्य अपरिच्छिन्नात्मकत्वं वक्तव्यं प्राप्तुमहम् इच्छामि तर्हि अपरिच्छिन्नात्मकस्यैव अन्यस्य ऐक्यं मया प्राप्तुम् इष्टव्यम् एतदपेक्षया शुद्धः पाठः अपरिच्छिन्नात्मकस्य तस्य प्रेप्सितत्वात् अहम् ऐक्येन प्राप्तुं कम् इच्छामि अपरिच्छिन्नात्मकं स्वरूपं प्राप्तुमिच्छामि इति प्रेप्सितत्वं पुरस्तात् प्रयोगाच्च सैषा अनस्तमिता देवता यद्वायुः इति तथा तौ वा एतौ द्वौ संवर्गौ वायुरेव देवेषु प्राणेषु इन्द्रियाणां मध्ये प्राणः इति भेदेन व्यपदिशति भेदेन व्यपदेशोऽपि अत्र अस्ति भवता ऐक्येन व्यपदेशाः प्रदर्शिताः अत्र तु भेदेन व्यपदेशाः प्रदर्श्यन्ते
अनस्तमिता देवता तस्य विनाशो नास्ति सर्वदा कार्यं कुर्वती देवता एव इति अस्तमयो नास्ति ते वा एते पञ्चान्ये दश सन्तस्तत्कृतम् इति च भेदेनैव उपसंहरति तस्मात् पृथगेव उपगमनं प्रधानवत् तस्मात् पृथगेव उपगमनम् अत्र चिन्तनम् उपासनम् इदानीं सूत्रं योजनीयं सूत्रं तु दृष्टान्तमात्रं प्रदर्शयति प्रधानवदेव तदुक्तम् इति सूत्रं प्रधानवत् इत्यत्र मीमांसा दृष्टान्तः यथा इंद्राय राज्ञे पुरोडाशम एकादशकपालं ज्ञायते खलु इंद्राय अधिराजाय इंद्राय स्वराज्ञे इत्यस्यां देवतात्रयमुक्तम् इत्यस्यां त्रिपुरोडाशिन्याम् इष्टौ त्रिहविष्का इष्टिः देवता अपि एका वा तिस्रः वा इति तिस्रः इति वक्तव्यम् इति उच्यते यतः इदं किमर्थम् अस्माकम् अपेक्षते इत्युक्ते इन्द्र एव खलु इति मत्वा अत्र विशेषणभेदः इन्द्रस्य तत्त्वतः एकत्वेपि इति वदन्ति भाष्यकाराः तथापि विशेषणविशिष्टरूपेण भेदो वक्तव्यः सत्यम् अन्यः इति मीमांसकरीत्या अत्र किञ्चित् वैलक्षण्यं वर्तते वदामि पश्यन्तु अत्र त्रिपुरोडाशिन्याम् इष्टौ सर्वेषाम् सर्वेषाम् अभिगमयन् कथमस्ति वाक्यम् अत्यछं वषट्कारम् इदं अछं वट्कारम् इति अस्ति अछं वट्कारम् इदम् अस्माकं व्यर्थः इत्यर्थः सत्यं व्यर्थः इत्यर्थः वक्तव्यः इदं वाक्यम् अत्र अस्माकं मीमांसायां नास्ति वा इत्युक्ते द्वादशलक्षण्याम् इदं न विचारितम् अत्र अस्ति कुत्र मुझे सङ्कर्षकाण्डः इति सङ्कर्षकाण्डे इदं वाक्यं सङ्कर्षकाण्डो नाम किमपि नास्ति अत्र द्वादशलक्षण्याः शेष एव तत्र इदं वाक्यं चिन्तितम् अत्र किं चिन्तितम् इति अत्र व्याख्याने वर्तते अछं वट्कारं तथैव सर्वेषाम् अभिगमयन् अवद्यत्यछं वट्कारम् अवद्यति सर्वेषाम् अभिगमयन् अवद्यति अछं वट्कारम् इति अतः वचनात् इन्द्राभेदाच्च सह प्रधान आशंकायां राजादिगुणभेदात् याज्यानुवाक्या सन्निधानाच्च व्यत्यास याज्यानुवाक्या व्यत्यासविधानाच्च यथान्यासमेव देवता पृथक्त्वात् सम्प्रदानपृथक्त्वं प्रधानपृथक्त्वं भवति किमुक्तम् अत्र एतावदेव अवदानम् एकम् इत्युक्तम् अवदानम् एकम् इति प्रथमतः निर्धारणं कृतम् एकदेश अवदानं तत्र एकदेशस्य पृथक्करणम् अवदानस्य एकत्वं निर्धारितं प्रथमतः अधिकरणे अवदानस्य एकत्वम् अवदानं तु इतः परं प्रधानाय खलु अवदानस्य एकत्वे सति प्रधानमपि सहैव इत्येव स्वभावतः दृश्यते परन्तु देवताभेदः अत्र अस्ति किल इति विशेषणभेदात् इति शङ्का भवति सत्यं विशेषणभेदात् देवताभेदे सत्यपि तत्त्वतः एकत्वं वक्तव्यम् इन्द्रः इत्येव इन्द्रः तत्त्वतः एकः अत्र किं स्वारस्यमिति वदामि सङ्कर्षकाण्डम् इति यदस्ति तत् प्रायेण वेदान्तरीतिमपि किञ्चित् अनुसृत्य गच्छति एवं दृश्यते
बहुषु अधिकरणेषु। अन्यथा शुद्धमीमांसकरीत्या देवतैक्यमेव नास्ति। अत्र किं वाक्येषु इन्द्राय राज्ञे इति एकः इन्द्रः, अधिराजत्वविशिष्टः इन्द्रः, राजत्वविशिष्टः इन्द्रः, स्वराजत्वविशिष्टः इन्द्रः। एते इन्द्राः भिन्नभिन्नदेवतारूपाः एव। एवं कथम् इत्युक्ते शब्दस्य देवतात्वं, शब्दस्तु भिन्नः, तत्र विशेषणशब्दः भिन्नः। शब्दस्य भेदात् देवता भिन्नैव इत्येव वदन्ति मीमांसकानां प्राचीनानां पद्धतिः। प्राचीनानां किं भवति, शब्ददेवतावादिनां मीमांसकानां मते। वेदान्तरीत्या तु इन्द्रः इति एकः पदार्थः, वाचकशब्दाः विद्यन्ते इत्येव। परन्तु इन्द्रः एकः इत्यस्यापि अर्थः कः वेदान्तरीत्या, देवता अधिकरणन्यायेन इन्द्रपदवी एका, इन्द्रपदवी एका। तत्र ईषद्विशेषणविशिष्टस्तु इन्द्रः औपाधिकभेदं प्राप्नोति इति वक्तव्यम्। एवञ्च तत्त्वतः अभेदः अभेदेपि इति भाष्ये अस्ति किल, तत्त्वतः अभेदेपि औपाधिकभेदः अस्ति किल इन्द्रस्य इत्युक्ते पूर्वपक्षिणा वक्तव्यम्, अस्तु औपाधिकभेदेपि तत्त्वतः अभेदः अस्ति किल इति। औपाधिकभेदः अस्तु, तत्त्वतः अभेदः अस्ति, इन्द्रस्तु एकः इति कृत्वा सहैव प्रदानमपि अवदानं सहैव चेत् प्रदानमपि सहैव इति पूर्वपक्षं कृत्वा तथा नास्ति, अवदानं सह भवतु तथापि पृथक् निर्देशबलात् देवतानाम् औपाधिके भेदे स्थिते तत्त्वतः एकत्वेपि पृथगेव प्रदानं कर्तव्यम् निर्णयः कृतः। तदत्र कथञ्चित् उपयुज्यते खलु। अत्र तु किं भवति, वस्तुगत्या कर्म भिन्नमेव, पृथक् त्यागः, कर्मभेदः उक्तः। त्रिवारं प्रक्षेपः अनुष्ठानं तथैव स्यात्, अथवा गृहीतं खलु, सहैव अवत्तं वर्तते, एवमेव स्थापनीयं स्यात्, एकैकम् एवमेव स्यात्, परन्तु तथा निर्णयः कृतः। इदमेव अत्र उच्यते, अत्र व्याख्याने अस्ति वा इति पश्यामि एकवारम्। एवं एवं सहावदानश्रुतेन ऐक्याच्च पुरोडाशानां सहक्षेपे प्राप्ते। अत्र पूर्वमेव आरब्धम्, अत्र विचारः, अधिकरणं सम्यक् लिख्यते रत्नप्रभायां। भवन्तः यदा तत्र अधिकरणं पठितुम् इच्छन्ति, पूर्वमीमांसा पठनीया इति नास्ति, अपेक्षित अंशस्तु सम्यक् रत्नप्रभायां लिखितो भवति, कुत्रचित् ब्रह्मविद्याभरणे इतोपि विस्तरेण लिखितो भवति। सौत्रं दृष्टान्तं व्याचष्टे प्रधानवती त्रयपुरोडाशाः अस्याः सन्ति इति त्रिपुरोडाहिनी इष्टिः तस्यां किं सह प्रदानम् उत भेदेन इति सन्देहे पूर्वपक्षमाः सर्वेषाम् इति। सर्वेषां देवानाम् आभिमुख्येन प्रापयन् हविः अवद्य, आभिमुख्येन प्रापणम् अवदानम् इति, हविः अवद्यति गृह्णाति। अच्छम्बट्कारम्, अत्र द्वेधा अर्थः लिखितः, वषट्काराख्यदेवताभागमित्यर्थः। अच्छम्बट्कारमित्यस्य वट्कारमित्यस्य वषट्काराख्यदेवताभागमित्यर्थः इति एकं व्याख्यानं। यद्वा सर्वदेवार्थे युगपदवदानं कार्यम् इत्यत्र हेतुः अच्छम्बट्कारमिति अव्यर्थत्वाय इत्यर्थः। अव्यर्थत्वाय इत्यर्थः। एकार्थम् अवत्ते हविषि शेषो यागानाम् अनर्थतया वृथा स्यात्। एकार्थम् अवत्ते हविषि शेषः याग अनर्हतया वृथा स्यात् इत्यर्थः। तर्हि सर्वं प्रदेयम् इति तावदेव। यदि प्रदाय अवदाय पूर्णं न त्यज्यते तर्हि अर्थं स्यात्।
न त्यक्तव्यमिति सर्वं प्रक्षेप्तव्यं पूर्वपक्षः एवं सः अवदानश्रुतेः ऐक्याच्च पुरोडाशानां सह प्रक्षेपे प्राप्ते ऐक्याच्च पुरोडाशानाम् ऐक्यात् पुरोडाशानाम् ऐक्यादित्येव अवदानं खलु सः अवदानं श्रुतम् ऐक्याच्च पुरोडाशानां सह प्रक्षेपे प्राप्ते अवदानं सह पुरोडाशस्तु एकः पुरोडाशभेदोऽपि नोक्तः पुरोडाशत्रयं न स्यात् वा भवेत् तत् कर्मस्वरूपं न ज्ञायते कीदृशी इयं वृष्टिः इति न ज्ञायते अस्तु भवतु सः प्रक्षेपे प्राप्ते पृथक् प्रक्षेपः इति सिद्धान्तमाह राजेति राजाधिराजस्वराजादिगुणभेदेन विशिष्टदेवताभेदादित्यर्थः किञ्च अध्वर्युणा यज इति प्रैषे कृते होत्र यो मन्त्रः पठ्यते सा याज्ञा अनुब्रूहि याज्ञा पुरोनिवाक्या इत्यनयोः अर्थवैलक्षण्यम् उक्तम् याज्ञा नाम का पुरोवाक्या नाम का इति का नाम याज्ञा अध्वर्युणा यज इति होतर्यज इति प्रैषे कृते होत्रा यो मन्त्रः पठ्यते यज इत्युक्ते कोऽर्थः याज्ञा मन्त्रं वद इत्यर्थः यज इति प्रैषे दत्ते होत्रा यो मन्त्रः पठ्यते सा याज्ञा अनन्तरम् अनुब्रूहि इति प्रैषानन्तरमन्त्रः पुरोनुवाक्या इति भेदोऽस्ति तत्र अस्यामिष्टौ प्रथमपुरोडाशप्रदाने या क्लुप्ता याज्ञा सा द्वितीयप्रदाने पुरोनुवाक्या या च पूर्वम् अनुवाक्या सा पश्चात् याज्ञा इति एवं व्यत्यासश्च वर्तते एकत्र या याज्ञा सा अन्यस्यां पुरोनुवाक्या तत्र सा या पुरोनुवाक्या सा अत्र याज्ञा व्यत्यासश्च वर्तते एतेन प्रयोगभेदः स्पष्टः ज्ञातः तर्हि प्रधानं युगपद् नास्ति इति स्पष्टं ज्ञायते तदेव अत्र इदं दृष्टान्तत्वेन उक्तं प्रकृते इदानीं दृष्टान्तः लब्धः खलु दृष्टान्तो जातः एव दृष्टान्तमात्रं सूत्रे उक्तमस्ति इदमेव आवर्तनं कर्तव्यमिति अत्र अस्ति तत्त्वतः अभेदः प्रदेयस्य इन्द्रस्य तत्त्वतः अभेदः अवदानं च युगपदस्ति तथापि प्रयोगः पृथक् कर्तव्यः इति आगतं खलु तद्वत् इति दृष्टान्तः तावदेव तदपेक्षया दृष्टान्ते किमपि विशेषो नास्ति अस्तु गत्या इदमपि दृष्टान्ते कर्तुं शक्यते अग्निहोत्रस्य एकत्वेपि सायङ्कालीनप्रयोगौ भिन्नौ पृथक् उपदेशात् कालभेदेन उपदेशात् इत्येव तदुच्यते एवं तत्त्वाभेदेपि आध्येयांशपृथक्त्वात् आध्यानपृथक्त्वमित्यर्थः आध्येयांशपृथक्त्वात् अत्रापि दृष्टान्ते पश्यतु यस्यै देवतायै हविर्गृहीतं तां मनसा ध्यायन् इत्यस्ति किल ये इदानीं यस् देवता भिन्ना जाता शब्दभेदेन इन्द्रः कति वर्तते इत्युक्ते इन्द्रः एको भवतु तथापि एतादृशविशेषणविशिष्टरूपेण यदा इन्द्रः उद्देष्टव्यः इन्द्रोद्देशनं कर्तव्यं देवतोद्देशन द्रव्यत्यागकाले इन्द्रोद्देशनं कर्तव्यं चेत् चतुर्थ्यन्तपदप्रयोगः कर्तव्यः चतुर्थ्यन्तपदप्रयोगो भिद्यते यदा विशेषणं भिद्यते इन्द्राय प्रदात्रे इति कथनकाले इन्द्राय राज्ञे इति प्रदात्रे न किम् अत्र इन्द्राय अधिराजाय इति वक्तुं न शक्यते समानकाले उच्चारयितुं न शक्यते अतः एव देवतैक्ये सति द्रव्यभेदे सत्यपि देवतैक्ये सह प्रदानम् इत्येव अनेके यागाः भवन्ति न देवतायाः ऐक्ये सम्प्रतिपन्नदेवताकत्वमिति उच्यते अयं शब्दः मीमांसाशास्त्रे सम्प्रतिपन्नदेवताकत्वं सम्प्रतिपन्नदेवताकत्वे सह प्रधानावगमात् एवं रीत्या लिखन्ति सम्प्रतिपन्नदेवता नाम एकदेवता इत्यर्थः देवतायाः ऐक्ये सति द्रव्याणां बहुत्वे वा कर्मणां बहुत्वेपि वा सहैव तन्त्रेण अनुष्ठानं प्रधानं सहैव इत्यस्ति कुतः इत्युक्ते देवतोद्देशनं युगपत् कर्तुं शक्यते यथा ऐन्द्रं दधि ऐन्द्रं पयः
द्रव्यं भिन्नं कर्मापि भिन्नं परन्तु ऐन्द्रम् इन्द्रदेवता उपपदेव प्रक्षेपः अवदानं क्रियते परन्तु युगपत् प्रक्षेपः खलु युगपदेकेन प्रक्षेपेण कर्मद्वयं निर्वर्तितं भवति कर्मभेदः यागत्रयम् अन्यथा न स्यात् यागत्रयम् अपेक्षते खलु त्यागः इति अस्तु तत् कर्तुं शक्यते इति त्यागः एकवारं तन्त्रेण प्रयोगः सः एकवारम् इत्युक्तं खलु भवता तन्त्रेण सः प्रयोगः चक्षुषा सकृदेव दृश्यते श्रोत्रेन्द्रिय सकृदेव श्रूयते तथापि कर्म यागद्वयम् अनुष्ठितं भवति अन्यथा यागत्रयं न स्यात् अमावास्यायां यागत्रयं नापेक्षते वा यागत्रयम् अपेक्षते खलु यागत्रयम् अनुष्ठितं न स्यात् द्वयोः तन्त्रेण अनुष्ठानं जातं कथं तन्त्रेण अनुष्ठातुं शक्यते अत्र किं भवति सः अनुष्ठानं खलु प्राप्तम् उत्सर्गतः अङ्गप्रधानानां साहित्यं प्रयोगविधिना साहित्यं बोधितं प्रयोगविधिना बोधितम् इदं साहित्यम् उत्सर्गतः एकक्षणवर्ति भवता एकस्मिन् क्षणे इदं कर्म कर्तुं शक्यते वा कर्तव्यं यावत् क्षणपर्यन्तं विलम्बः सह्यते अगत्या सह्यते इत्येव इदानीं यागद्वयं सकृत् कर्तुं शक्यते वा प्रदानं सकृत् कर्तुं शक्यते वा सकृत् क्रियतां यावत् सकृत् कर्तुं शक्यते तावत् सकृत् इत्येव युगपदित्येव अधिकं विलम्बं न सहते इति तस्मात् अत्र यागद्वयं यदा भवति तदानीं सः कर्तुम् अशक्तिः प्राप्ता कुतः उद्देशनं युगपत् कर्तुं न शक्यते इति देवतावाचकचतुर्थ्यन्तपदोच्चारणं कर्तव्यम् इदं सकृत् युगपत् कर्तुं न शक्यते यदा देवता भिन्ना भवति तद्वाचकं पदं भिन्नं भवति अत्रापि वेदान्तरीत्या देवता कदाचित् एका एव स्यात् तथापि वाचकं पदं भिन्नं यदि जातं युगपत् उच्चारणं न शक्यते इति कृत्वा देवतोद्देशनरूपा क्रिया युगपत् कर्तुं न शक्यते कृत्वा कालविलम्बः स्वीकृतः पृथक् पृथक् अनुष्ठानं प्राप्तं यदा तु शब्दः एको जातः तर्हि युगपदेव प्रधानम् इति अत्र किं भवति शब्दः भिन्नः शब्दो भिन्नः तस्मात् पृथगेव प्रयोगः कर्तव्यः एवञ्च भेदेन शब्दानां कथनं किमर्थम् इत्युक्ते भेदेन अनुष्ठापनाय खलु तदेव उक्तम् एवं तत्त्वाभेदेपि अध्येयांश आध्येयांशपृथक्त्वात् आध्यानपृथक्त्वमित्यर्थः अत्रापि आध्येयांशः देवतायाः स्वरूपं ध्यातव्यं ध्यानं नाम इदानीं शब्दोच्चारणपूर्वकं ध्यानं कर्तव्यं तत् पृथगेव कर्तव्यम् इति कृत्वा प्रयोगभेदः जातः इदानीम् अत्र दृष्टान्ते कथमस्ति इन्द्रः एको भवतु तत्त्वतः विशेषणभेदात् औपाधिकभेदो जातः तर्हि द्वयोरपि इन्द्रियोः त्रयाणामपि इन्द्रियाणां पृथगेव चिन्तनं कृत्वा त्यागः कर्तव्यः चतुर्थ्यन्तपदोच्चारणमपि पृथगेव कर्तव्यं दार्ष्टान्तिके तु किं वायुप्राणयोः तत्त्वतः एकत्वेपि देवतायाः एव एकत्वेपि देवता एका एव भवतु तथापि वायुप्राणयोः पृथगेव चिन्तनम् आध्यानं कर्तव्यम् तदुक्तं सङ्कर्षे नाना वा देवता पृथग्ज्ञानात् इति सङ्कर्षकाण्डे सूत्रं नाना वा देवता पृथग्ज्ञाना इति इदमेव पृथग्ज्ञाना पृथक् चिन्तनीयत्वात् पृथग्ज्ञाना इत्यस्ति पृथक् न्यायमानत्वात् इत्येव तत्र तु द्रव्यदेवता भेदात् यागभेदो विद्यते न एवम् इह विद्याभेदोऽस्ति इदं वैलक्षण्यं दृष्टान्तदार्ष्टान्तकयोः किञ्चित् वैलक्षण्यमपि अस्ति तत्र किं भवति द्रव्यदेवतयोर्भेदात् कर्मभेदो वर्तते कर्मभेदः प्रधानभेदश्च तत्र कर्मभेदः प्रधानभेदः अवदान ऐक्यम् अत्र तु कर्मभेदो नास्ति उपासनम् एकमेव इदं परन्तु प्रयोगभेदमास्ति एकमेव इदम् उपासनं वायुप्राणयोः एकस्यैव उपासनस्य अग्निहोत्रस्य सायङ्कालीन भेदवत् अग्निहोत्रम् एकमेव सायं प्रातःकालीन प्रयोगभेदवत् अत्रापि एकमेव उपासनं प्रयोगभेदमात्रम् इति दृष्टान्तदार्ष्टान्तयोः
अस्मादिकयोः इदं वैलक्षण्यमस्ति अपेक्षितांशे दृष्टान्तः अयं स्वीकर्तव्यः तदेव तत्र तु दृष्टान्ते कर्मभेदः अपि वर्तते तथा न। नास्ति तावन्मात्रं वैलक्षण्यम् उपक्रमोपसंहाराभ्याम् अध्यात्म अधिदैवतोपदेश उपदेशेषु एकविधानप्रतीते उपक्रमोपसंहाराभ्याम् एकमेव इदमुपासनमिति विधीयते इति प्रतीयते अपि च अधिदैवतोपदेशेषु आध्यात्मिक अधिदैवतोपदेशेष्वपि प्रत्यभिज्ञा उक्ता एका एव तत्त्वतः अभेदश्च उच्यते खलु एवञ्च तत्त्वतः अभेदवर्णनस्यापि प्रयोजनं वक्तव्यं तत् किं प्रयोजनम् उपासना ऐक्यं प्रयोजनम् उपासना ऐक्यसिद्धिः विद्यैक्येपि तु अध्यात्म अधिदैव भेदात् प्रवृत्तिभेदो भवति प्रवृत्तिभेदो नाम प्रयोगभेदो भवति प्रयोगभेदः अग्निहोत्रे इव सायं प्रातःकालभेदा इदं किं भेदात् प्रयोगभेदः समीचीनतरम् उदाहरणमिदं यदा तत्र कर्मभेदोऽपि नास्ति प्रयोगभेदमात्रम् अत्रापि उपासनाभेदो नास्ति प्रयोगभेदमात्रं सूत्रकारेण दत्ते उदाहरणे तु स्वल्पं वैलक्षण्यमस्ति इत्येतावदभिप्रेत्य प्रधानमदित्युक्तम्